ॐ महत्यै नमः ॐ चेतनायै नमः ॐ मायायै नमः ॐ महागौर्यै नमः ॐ महेश्वर्यै नमः ॐ महोदाराय नमः ॐ महाबुद्धै नमः ॐ महाकाल्यै नमः ॐ महाबलायै नमः ॐ महासुधायै नमः ॐ महानिद्रायै नमः ॐ महामुद्रायै नमः ॐ महोदयायै नमः ॐ महानिद्रायै नमः ॐ महालक्ष्म्यै नमः ॐ महाभोगायै नमः ॐ महामोहायै नमः ॐ महाजयायै नमः ॐ महातुष्ट्यै नमः ॐ महारज्जाय नमः ॐ महाघोरायै नमः ॐ महादृत्यै नमः ॐ महादंस्रायै नमः ॐ महाकान्त्यै नमः ॐ महापद्माय नमः ॐ महास्मृत्यै नमः ॐ महामेधायै नमः ॐ महाबोधाय नमः ॐ महास्तानाय नमः ॐ महातपसे नमः ॐ महारावायै नमः ॐ महारोषायै नमः ॐ महायुधायै नमः ॐ महाबन्धसंहार्यै नमः ॐ महाभयविनाशिन्यै नमः ॐ महानेत्राय नमः ॐ महावक्त्राय नमः ॐ महावक्षसे नमः ॐ महाभुजायै नमः ॐ महामहीरुहायै नमः ॐ पूर्णायै नमः ॐ महाचायायै नमः ॐ महानघायै नमः ॐ महासाङ्ख्यै नमः ॐ महास्वासाय नमः ॐ महापर्वतनन्दिन्यै नमः ॐ महाब्रह्ममयै नमः ॐ मात्रे नमः ॐ महासारायै नमः ॐ महाकृत्यै नमः ॐ महत्यै नमः ॐ पार्वत्यै नमः ॐ स्निग्धाय नमः ॐ चर्चिताय नमः ॐ शिवप्रदायै नमः ॐ महाक्षान्त्यै नमः ॐ महाभ्रान्त्यै नमः ॐ महामन्त्रायै नमः ॐ महामाकृत्यै नमः ॐ महाकुलायै नमः ॐ महालोलायै नमः ॐ महामायायै नमः ॐ महाफलायै नमः ॐ महानीलायै नमः ॐ महाशीलायै नमः ॐ महाबलायै नमः ॐ महाकालाय नमः ॐ महाचित्रायै नमः ॐ महासेतवे नमः ॐ महाहेतवे नमः ॐ महाविद्यायै नमः ॐ यशस्विन्यै नमः ॐ महासाध्याय नमः ॐ महासत्यायै नमः ॐ महाबुद्धै नमः ॐ महागत्यै नमः ॐ महादुःस्वप्ननासिन्यै नमः ॐ महामोक्षप्रदायै नमः ॐ महापक्षायै नमः ॐ महायशस्विन्यै नमः ॐ महाभद्रायै नमः ॐ महावाण्यै नमः ॐ महारोगविनाशिन्यै नमः ॐ महाधारायै नमः ॐ महाकार्यायै नमः ॐ महामार्यै नमः ॐ केचर्यै नमः ॐ महाक्षीमङ्कर्यै नमः ॐ महाक्षमायै नमः ॐ महैश्वर्यप्रधायिन्यै नमः ॐ महाविषज्ञै नमः ॐ विषदायै नमः ॐ महादुर्गविनाशिन्यै नमः ॐ महावर्षायै नमः ॐ महातयायै नमः ॐ महाकैलासवासिन्यै नमः ॐ महासुभद्रायै नमः ॐ सुभगायै नमः महाविद्याय नमः ॐ महासत्यै नमः ॐ महाप्रत्यङ्गिराय नमः ॐ महानित्यायै नमः ॐ महाप्रलयकारिण्यै नमः ॐ महाशक्त्यै नमः ॐ महामत्यै नमः ॐ मह्यै मङ्गलकारिण्यै नमः ॐ महादेव्यै नमः ॐ महालक्ष्म्यै नमः ॐ महामात्रे नमः ॐ महापुत्रायै नमः ॐ महिषासुरमर्दिन्यै नमः